गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ಇದು ಅತ್ರ ಭಾಷ್ಯೆ लोकानां सृष्टि अत्र किमपि टिप्पणमस्ति किं नास्ति। कान् लोकान् असृजत न तत् अग्रे आगमिष्यति अल्लवे। कान् लोकान् असृजत अनन्तरमेव अत्र किञ्चित् वक्तव्यं चेत् ब्रूमः। किमपि अस्ति अत्र असत्वादिगळु इति, तत्र पाठभेदमेव अधिकृत्य श्रीचरणाः किमपि वदन्ति, एवं किल। पाठभेदम् अधिकृत्य असद्वादी असद्वाद्यादि इति भाष्य पाठः अस्ति, किन्तु असद्वादी इत्येव असद्वादिपक्षाः न प्रसज्यन्ते सुनिराकृताश्च भवन्ति इति। तेन असदिति नास्त्येव किमपि। यत् पूर्वम् आत्मैव आसीत् अनन्तरं च आत्मैव जायते। अन्यत् आत्मनो अन्यत् जायते इति उक्तं किं? सृष्टेः पूर्वम् आत्मा एक एव आसीत्, स एव ईक्षित्वा अन्यत् सर्वम् असृजत्। स एव ईक्षित्वा यदा सृजति, किं सृज्यमानम् आत्मनो अतिरिक्तं कश्चन अभिनवः पदार्थः, अतिरिक्तः कश्चन अभिनवः न अभिनवः, किन्तु आत्मैव जायते। आत्मैव जगद्रूपेण जायते इत्युक्ते अस्तित्वमेव अस्ति। आत्मनः यद् अस्तित्वं तदेव अस्तित्वं जगतोऽपि भवति। नूतनपदार्थः न सृज्यते। अत एव अत्रोक्तम् आत्मान्तरेण। यथा मायावी ऐन्द्रजालिकः आत्मानमेव आत्मान्तरत्वेन रूपान्तरत्वेन दर्शयति, तथा अत्र आत्मैव आत्मान्तरत्वेन रूपान्तरत्वेन दर्शयति। अतः न किञ्चित् असद्वादी अत्र पश्य। शून्यवादिनो मन्यन्ते असदेव जायते इति। नैयायिकाः वैशेषिकाः मन्यन्ते सृष्टेः पूर्वम् अविद्यमानं सृज्यते इति। ते सृष्टेः पूर्वम् अविद्यमानं सृज्यते, सृष्टेरनन्तरं विद्यते। नैयायिकाः सृष्टेः पूर्वम् असत् मन्यन्ते, सृष्टेरनन्तरं कार्यस्य सत्वं कारणस्य असत्वम् इति मन्यन्ते। ಅಂದರೆ ಸೃಷ್ಟೇಹ ಪೂರ್ವಂ ಅಸತ್ವಂ. ಶೂನ್ಯವಾದಿನಃ ಪೂರ್ವಮಪಿ ಅಸತ್ ಅನಂತರಮಪಿ ಅಸತ್ ಸದಾಪಿ ಅಸತ್. ಅಸದಿತ್ಯುಕ್ತೆ ಸದಾ ಅನನ್ವಿತಂ. ಸತ ಅಂದರೆ ಅನ್ವಿತಂ ಇತ್ಯುಕ್ತೆ ಅಧಿಷ್ಠಾನಭೂತಂ. ಸದ್ರೂಪ ಅಧಿಷ್ಠಾನಂ ಯಸ್ಯ ನಾಸ್ತಿ. ಯಥಾ ಸುವರ್ಣಂ ಅಧಿಷ್ಠಾನಂ ಆಭರಣಸ್ಯ ಭವತಿ, ಸುವರ್ಣಾನ್ವಿತಮೇವ, ಸುವರ್ಣ ಅನುಗತಮೇವ, ಸುವರ್ಣಾನ್ವಿತಂ ಸುವರ್ಣೇನ ಅನ್ವಿತಂ ಸುವರ್ಣೇನ ಅನುಗತಮೇವ ಆಭರಣಂ ಜಾಯತೆ. ಅಥವಾ ಜಲೇನ ಅನುಗತಂ ಜಲೇನ ಅನ್ವಿತಂ ಉಭಯೋರಪಿ ಏಕ ಏವ ಅರ್ಥಃ. ಜಲೇನ ಅನ್ವಿತಂ ಅಥವಾ ಜಲೇನ ಅನುಗತಮೇವ ತರಂಗः ದೃಶ್ಯತೆ. तेन जलात् किञ्चित् पृथक् न जायते. पृथक् इत्युक्ते सदनन्वितं. सद्रूप आत्मतो अतिरिक्तमित्युक्ते तस्य उपादानत्वेन सदात्मा नास्ति चेत्, उपादानत्वेन सदात्मा नास्ति चेत् तत् असद् भवति। ते शून्यवादिनः सृष्टेः पूर्वमपि कारणम् असत्, सृष्टेरनन्तरमपि कार्यमपि असत्, उभयोरपि असत्वं मन्यन्ते ते शून्यवादिनः। किन्तु नैयायिकाः वैशेषिकास्तु
सृष्टेः पूर्वम् असत् असतः सत् जायते इति मन्यन्ते। अत एव अत्र उक्तम् असद्वाद्यादि। असद्वादी इत्युक्ते असद्वादी इत्यादयः। असद्वादिनः के? शून्यवादिनस्तु पूर्ण असद्वादिनः, वैशेषिकास्तु पाक्षिक असद्वादिनः। एतान् भाष्यकारः वर्णयति यत् किमुच्यते वैनाशिकाः इति। वैनाशिकाः शून्यवादिनः वैनाशिकाः, नैयायिकाः अर्धवैनाशिकाः इति वदन्ति। अत्र तदधिकृत्य किञ्चित् कन्नडभाषायां टिप्पणमस्ति, पठामः। ಕಾರ್ಯಕಾರಣ ಉಭಯ ಅಸದ್ವಾದಿ ಪಕ್ಷಾಶ್ಚ ಎಂದಿದ್ದರೆ ಸಿ ಕಾರ್ಯಕಾರಣ ಉಭಯ ಅಸದ್ವಾದ ಅಂದರೆ ಕಾರಣಂ ಅಸತ್ ಕಾರ್ಯಮಪಿ ಅಸತ್ ಉಭಯೋರಪಿ ಅಸತ್ವವಾದ ತಾದೃಶಃ ಪಾಠಃ ಅಸ್ತಿ ಚೇತ್ ಯುಜ್ಯತೆ। किन्तु अत्र किमस्ति? कीदृशः पाठः? कार्यकारण उभय असत्वाद्यादि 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 पक्षाश्च असत्वाद्यादि पक्षाश्च करेक्ट आಗಿದೆ। ಕಾರ್ಯಕಾರಣ ಉಭಯ ಅಸತ್ ಅಲ್ಲವೇ? ಉಭಯ ಅಸತ್ವಾದ್ಯಾದಿ ಪಕ್ಷಾಶ್ಚ ಇತಿ ಎಂದಿದ್ದರೆ ಸಾಕಾಗ್ತದೆ। ಕಾರ್ಯಕಾರಣ ಉಭಯ ಅಸತ್ವಾದಿ, ಓಹೋ ವಾದ್ಯ ಆದಿ ತನಪೇಕ್ಷಿತಂ ಸಿ ಭೇದಕ್ಕಃ ಇತಿ ವಕ್ತವ್ಯಂ। ಸಿ ಕಾರ್ಯಕಾರಣ ಉಭಯ असत्वादी पक्ष। उभय असद्वादी इत्युक्ते कारणं नास्ति कार्यं नास्ति, नास्ति इत्युक्ते एवम् अवगन्तव्यं। नास्ति इत्युक्ते न दृश्यते इति नार्थः। नास्ति इत्युक्ते न दृश्यते इति नार्थः। दृश्यते किन्तु सदनन्वितम् अस्ति, सता अन्वितं सता अनुगतं नास्ति। सद्रूपब्रह्म तेषाम् अधिष्ठानतया नास्ति इत्यर्थः। सदैव नास्ति, सद्रूप ब्रह्म नास्त्येव इति मन्यन्ते। अस्तु, अत्र आदिपक्षः आदिशब्दः अनपेक्षितः इति श्रीचरणाः मन्यन्ते। ಎಂದಿದ್ದರೆ ಸಾಕಾಗಿರುತ್ತದೆ ತಾದೃಶ ಅಂದರೆ ಆದಿಪದರಹಿತ ಪಾಠಃ ಆದಿಪದರಹಿತ ಪಾಠೇನೈವ ಅಲಂ ಅನಪೇಕ್ಷಿತ ಕಾರಣವಿಲ್ಲದೆ ಸ್ವಭಾವದಿಂದಲೇ ಕಾರ್ಯವುಂಟಾಗುವುದೆಂಬರ ಮತ ಸಿ ಕಾರಣವಿಲ್ಲದೆ ಕಾರಣಾಭಾವೇ ಅಪಿ ಸ್ವಭಾವೇನೈವ ಜಾಯತೆ ಏತತ್ ಸರ್ವಂ ಆನಂದಗಿರೇರಿತ್ಯಭಾತಿ ಇದೆಲ್ಲ ಆನಂದಗಿರೇರೇವ ಹೆಸರಿಡದೆ ಕೆಲವೊಮ್ಮೆ ಕದಾಚಿತ್ ಆನಂದಗಿರೇಃ ನಾಮ ಗೃಹ್ಣಂತಿ ಕದಾಚಿತ್ ನಾಮ ಅಗೃಹೀತ್ವಾ ಅತ್ರ ಲಿಖಂತಿ ಕಾರಣವಿಲ್ಲದೆ ಕಾರಣಂ ವಿನಾ ಸ್ವಭಾವೇನೈವ ಕಾರ್ಯಂ ಜಾಯತೆ ಇತಿ ಚಾರ್ವಾಕಾನಾಂ ಮತಂ। ते ईश्वर कारणमेव अनपेक्षितं जगत् स्वभावेनैव जायते। स्वभावेन इत्युक्ते शून्यादित्यर्थः। ಕಾರಣದಲ್ಲಿಲ್ಲದ ಅಸತ್ ಕಾರ್ಯವು ಹೊಸದಾಗಿ ಉಂಟಾಗಬಹುದು ವೈಶೇಷಿಕ ನೈಯಾಯಿಕ ವೈಶೇಷಿಕಾನಾಂ ಕಾರಣಂ ವಿನೈವ ಸ್ವಭಾವೇನ ಜಗಜ್ಜಾಯತೆ ಇತಿ ನಾಸ್ತಿಕಾನಾಂ किमुच्यते चार्वाकानां लोकायतिकानां एक एव नामान्तरमेव वदामि। लोकायतिकाः नास्तिकाः चार्वाकाः एतानि सर्वाणि नामानि एकस्यैव। सो लोकायतिकाः मन्यन्ते कारणं विना स्वभावेनैव जगज्जायते। वैशेषिकाः मन्यन्ते कारणदಲ್ಲಿಲ್ಲದ असत्कार्यವು ಹೊಸದಾಗಿ ಉಂಟಾಗುವುದು ಕಾರಣೇ ಅವಿದ್ಯಮಾನಂ। ಕಾರಣೇ ಯಥಾ ಸೃಷ್ಟೇಃ ಪೂರ್ವಂ ಪರಮಾಣವಃ ಆಸನ್ ಉಪಾದಾನಕಾರಣತ್ವೇನ ಪರಮಾಣವಃ ನಿಮಿತ್ತಕಾರಣತ್ವೇನ ಈಶ್ವರಃ। एतत्तु नैयायिकपक्षः तर्कशास्त्रे अस्माभिः आवाभ्याम् अधीतम्। आवाभ्यां तर्कशास्त्रे अधीतं। नैयायिकानां वैशेषिकानां पक्षेण किं भवति? परमाणवः उपादानकारणानि ईश्वरश्च निमित्तकारणं परमाणुषु अविद्यमानम् अभिनवं किञ्चित् कार्यं जायते। यज्जायते तत् परमाणुः परमाणौ अविद्यमानं नूतनतया जायते इति नैयायिकानां पक्षः।
किन्तु तत्र अविद्यमानं न जायते इति साङ्ख्याः मन्यन्ते। साङ्ख्याः मन्यन्ते अविद्यमानं जनितुं न शक्नोति। सर्वथा अविद्यमानं कथं जायते? जनितुं न शक्नोति। अत एव तत्र विद्यमानमेव अप्रकटितं, विद्यमानमेव अव्यक्तमासीत् व्यक्तं भवति इति साङ्ख्याः मन्यन्ते। वैशेषिकाः अविद्यमानमेव नूतनं सर्वथा नूतनं जायते इति। वैशेषिकाः मन्यन्ते ते परमाणून् न मन्यन्ते, नाङ्गीकुर्वन्ति। परमाणुस्थाने जगतः उपादानकारणं त्रिगुणं, त्रिगुणाः सत्वरजस्तमोगुणाः त्रिगुणात्मिका प्रकृतिः, ते प्रधानम् इति मन्यन्ते। त्रिगुणात्मिका प्रकृतिः अस्तु, अत्र उपादानकारणं परमाणवो वा त्रिगुणाः वा इति न चर्चा विषयः, न प्रकृतः। दट् इस् नाट् द पायिण्ट् हियर्। न प्रकृतः। उपादानकारणं परमाणवो वा प्रधानं वा इति न प्रकृतः। किन्तु यत्किंचन उपादानकारणं भवेत्, ततः कार्यं कथं जायते, कीदृशं कार्यं, जायमानं कार्यं पूर्वं कारणे विद्यमानः सन् आविर्भवति अथवा अविद्यमानः सन् किञ्चित् अभिनवम् आविर्भवति, अयमेव प्रकृतः। विचारविषयस्तु अयमेव। तत्र वैशेषिकाः परमाणुषु सर्वथा अविद्यमानः अभिनवः जायते, अभिनवं जगज्जायते इति मन्यन्ते। साङ्ख्यास्तु उपादानकारणे अव्यक्तः आसीत्, अव्यक्तं व्यक्ति भवति, तावदेव। सर्वथा अविद्यमानं जनितुं न शक्नोति। सर्वथा अविद्यमानं नूतनतया न जायते, न वा जनितुं शक्नोति, न शक्यते। तत् अव्यक्तम् आविर्भवति, प्रकटीभवति, तावदेव इति मन्यन्ते। अनन्तरं एवं विविधपक्षाः सन्ति। ವೈಶೇಷಿಕರ ಮತ, ಕಾರ್ಯವು ಕಾರಣವು ಎರಡೂ ಅಸತ್ತೇ ಎಂಬ ಶೂನ್ಯವಾದಿಗಳ ಮತ. ಕಾರಣಮಿತಿ ಅಸತ್, ಕಾರ್ಯಮಪಿ ಅಸತ್. ಅಸದಿತ್ಯುಕ್ತೆ ಸದನ್ವಿತಮೇವ ನಾಸ್ತಿ, ಅಂದರೆ ಸದ್ರೂಪೇಣ ನಾನುಭೂಯತೆ, ಕಿಂತು ಅಯಂ ತು ಅನುಭವ ವಿರುದ್ಧ. ಭಾಷ್ಯಕಾರः ಬ್ರೂತೆ ಯಕ್ಕಶ್ಚನ ಪದಾರ್ಥಃ ಸದನ್ವಿತಮೇವ ಅನುಭವಗಮ್ಯೋ ಭವತಿ. ಯಕ್ಕಶ್ಚನ ಪದಾರ್ಥಃ ಸದನ್ವಿತಃ ಏವ ಅನುಭವಂ ಆರೋಹತಿ. ಪಶ್ಯ, ಅನುಭವೇ ಕಥಂ ಅನುಭೂಯತೆ. ಪುಸ್ತಕಂ ಪಶ್ಯ, ಪುಸ್ತಕಂ ಅಸ್ತೀತಿ ಅನುಭೂಯತೆ ಅಥವಾ ಪುಸ್ತಕಂ ನಾಸ್ತೀತಿ ಜ್ಞಾಯತೆ. अस्तित्वेनैव ज्ञायते. यक्कश्चन पदार्थः कुड्यम् अस्ति, किमुच्यते वातायनमस्ति, पटलमस्ति, यत्किमपि वस्त्रम् अस्ति, पुस्तकम् अस्ति, घटः अस्ति, सर्वोऽपि पदार्थः अस्ति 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 इति सद्बुद्ध्यन्वितमेव, सदन्वितमेव अनुभूयते. असदन्वितं न केनचित् अनुभूयते. अतएव सत् इति तस्य उपादानकारणत्वेन अस्त्येव. सत्तु उपादानकारणत्वेन अस्ति इति अद्वैतिनां मतम्. अत्र चार्वाकाः कारणं नाङ्गीकुर्वन्ति, वैशेषिकाः कारणम् अङ्गीकुर्वन्ति, किन्तु कारणे कार्यं पूर्वम् अविद्यमानः सन् अभिनवं जायते इति मन्यन्ते. शून्यवादिनस्तु कारणं नास्ति, कार्यं नास्ति, सदेव नास्ति, अस्तित्वमेव नास्ति, सर्वं केवलं भ्रान्तिमात्रम् इति. निरधिष्ठानभ्रान्तिः इति. अधिष्ठानं विना, उपादानकारणं विना भ्रान्तिर्जायते. एतद् एक्स्प्लनेशन् तु इदं तु विवरणं, एतेषां या इयं प्रक्रिया तत् अनुभवविरुद्धा. सर्वथा अविद्यमानं कथम् अनुभवगम्यं भवति. आत्मा स्यात्, आत्मापि नास्ति इति. आत्मापि नास्ति इत्युक्ते अहं नास्मि इति व्याघातो भवति, वचो व्याघातः. अपि कश्चन वक्तुं शक्नोति अहं नास्मि इति. अहं नास्मि, मम माता नासीत्,
माता नास्ति चेत् त्वं कथं जातः? मातृविना पितृविना जातोऽसि। तत्तु अनुभवविरुद्धः, सर्वप्रमाणविरुद्धः। अत एव तादृशः नाङ्गीकर्तुं शक्यते। किन्तु तेषां पक्षे तु प्रतीयमानजगतः निषेधे एव तात्पर्यं। केचन मन्यन्ते शून्यवादिनस्तु इन्देर् परमतात्पर्येण अद्वैतिनः एव। किन्तु केचन मन्यन्ते किन्तु ते प्रातीतिकजगतः एव जगत् निषेधपरायणाः। शून्यवादस्य तात्पर्यं कुत्र अस्ति? प्रातीतिकजगतः निषेधे एव। प्रातीतिकजगन्निषेधे तात्पर्यमस्ति, परमात्मस्वरूपस्यैव निराकरणे तात्पर्यं नास्ति इति मन्यन्ते। किन्तु ते तथा स्पष्टं न वदन्ति। तथा अद्वैतिनः यत् अद्वैतिनां पक्षमपि पूर्वपक्षीकृत्य किमुच्यन्ते निरस्यन्ति, खण्डयन्ति। यदि तदेव तेषां तात्पर्यं, परमतात्पर्यम् अथवा मुख्यतात्पर्यम्, अद्वैतसिद्धान्तम् अङ्गीकुर्युः, अद्वैतस्य विरोधिनः न भविष्यन्। किन्तु अद्वैतिनां विरोधिनः एव अभूवन्। अत एव नायं तेषाम् अभिप्रायः इति भाति। अस्तु शून्यवादिनः कारणस्यापि असत्वं कार्यस्यापि असत्वम् अंगीकुर्वते। अनन्तरं पश्य, ಈ ಮೂರನ್ನು ನಿರಾಕರಿಸಿದಂತೆ ಆಯಿತು ಎಂದು ಭಾವ. ಅಸದ್ವಾದ್ಯಾದಿ ಇತ್ಯುಕ್ತೆ असत्वाद आदि. असत्वादः इत्युक्ते केवलं बौद्ध शून्यवादिनामेव असद्वादः। अनेन आदिपदेन चार्वाकानां वैशेषिकानामपि पक्षः निराक्रियते इति तात्पर्यं कर्तुं शक्यते। तात्पर्यं निश्चेतुं शक्यते, ಅವಸಿತುಂ ಶಕ್ಯತೆ. ಶೂನ್ಯವಾದಿಗಳ ಮತ ಈ ಮೂರನ್ನು ನಿರಾಕರಿಸಿದಂತೆ ಆಯಿತು ಎಂದು ಭಾವ. ಏತೇಷಾಂ ತ್ರಯಾಣಾಂ ಏತೆ ತ್ರಯಃ ಅಪಿ ಪಕ್ಷಾಃ ನಿರಾಕೃತಾಃ ಭವಂತಿ. ನಿರಾಕರಿಸಿದಂತೆ ಆಯಿತು ಅಂದರೆ ನಿರಾಕೃತಾಃ ಭವಂತಿ, ನಿರಸ್ತಾ ಭವಂತಿ. ಅನಂತರಂ ವಾಕ್ಯಂ, ಕಾರಣವು ಕಾರ್ಯವು ಬ್ರಹ್ಮವೇ ಎಂಬುದು ಸಿದ್ಧಾಂತ. पूर्वपक्षिणः सिद्धान्तं निराकृत्य अधुना अद्वैतसिद्धान्तं सिद्धान्तिनः पक्षं ब्रूते. किं तत्? कारणमप्यस्ति कार्यमप्यस्ति उभयमपि ब्रह्मैव. ब्रह्मणो अतिरिक्त, ब्रह्म इत्युक्ते तत् सद्रूपमेव ब्रह्मण सदः अतिरिक्तं न किञ्चिदस्ति, न वा ऊहितुमपि शक्यते. न वा ऊहितुं शक्यते. यः कश्चन सदन्वितमेव सदाश्रितमेव जगद्भाति, अथवा सर्वमपि भाति सदाश्रितमेव. सद्विरहः नास्ति कश्चन, ऊहितुमपि न शक्यते. तावदेव. असद्वाद्यादि इति ಎಂಬ ಅಸ್ಮಿನ್ ಪಾಠೆ ಆದಿ ಎಂಬುದಕ್ಕೆ ಪರಿಣಾಮವಾದಿ ಎಂಬ ಅರ್ಥವನ್ನು ವ್ಯಾಖ್ಯಾನಕಾರರು ಕೊಟ್ಟಿರುತ್ತಾರೆ. ಆದಿಪದೇನ ಪರಿಣಾಮವಾದ. ಪರಿಣಾಮವಾದಿನಃ ಸಾಂಖ್ಯಾಃ ಅಥವಾ ಕೇಚನ ದ್ವೈತಾದ್ವೈತವಾದಿನಃ. ಅತ್ರ ಆನಂದಗಿರಿ ವ್ಯಾಖ್ಯಾನಕಾರ ಇತ್ಯುಕ್ತೆ ಆನಂದಗಿರಿ. ಇಲ್ಲಿ ನೋಡಿ, ಆನಂದಗಿರಿ ಹೆಸರು ತಗೊಂಡರಲ್ಲ. ಆನಂದಗಿರಿ ತು ಪರಿಣಾಮವಾದಿನಃ ಕೇಚನ ಸಂತಿ, ಆದಿಪದೇನ ಪರಿಣಾಮವಾದಿನಃ ಗ್ರಹೀತವ್ಯಾಃ ಇತಿ. ಅತ್ರ ಅಸದ್ವಾದಿ असद्वादिनः एकः शब्दः, आदि द्वितीय शब्दः. असद्वादि इति पदेन एते त्रयः पक्षाः अत्र निश्चीयन्ते. असद्वादि इत्यनेन शब्देन. आदिपदेन अन्यः कः पक्षः? अन्यः कः पक्षः अत्र आदिपदेन उच्यते? आदिपदेन लक्ष्यते, अथवा आदिपदेन उच्यमानः परिणाम आदिपदमेव अनपेक्षितम् इति श्रीचरणैः आदिपदं निरस्य
आदिपदपाठं निरस्य स पाठः प्रामादिकपाठो भवेदिति मत्वा असद्वादि इत्यनेनैव प्रयोगेन अलम्। तेन एते त्रयो असद्वादिनः आयान्ति, निराकृता भवन्ति। चतुर्थः असद्वादिनः सकाशात् असत्वादेरन्यः कश्चन पक्षो नास्त्येव। यदि आदिपदात् कः पक्षः अत्र सूच्यते, कः पक्षः अत्र विवक्षितः, कः पक्षः अत्र विवक्षितः इति विचारिते टीकाकारैरुक्तं परिणामवादी इति। परिणामवादी असद्वादी न भवति, असदिति न मन्यन्ते, किन्तु सदेव अस्ति, किन्तु सद् परिणमते इति मन्यन्ते। असद्वादिनस्तु असदेव जायते इति मन्यन्ते। एते तु परिणामवादी तु सद्वादी, पूर्वं सद्रूपब्रह्म कारणतया अस्ति, कार्यमपि आसीत्, किन्तु परिणामपूर्वकं तद् कार्यं जायते इति। आभरणं सुवर्णात् जायते, कथं परिणामपूर्वकं जायते। सुवर्णं किञ्चित् परिणमति इति मन्यते, जलमपि किञ्चित् परिणमति इति, किन्तु जगतः जलस्य परिणामः सुवर्णस्य परिणामः न अनुभवगोचरः, न कस्यचित् अनुभवगोचरो न भवति। सुवर्णं न परिणमते, परिणमति चेत् कारणं कारणतया न तिष्ठति, कारणं क्षीयते, कारणं क्षयं प्राप्नोति यदि परिणमति चेत्। वस्तुतः परिणमति चेत् कारणं क्षयं प्राप्य, कारणं क्षयं प्राप्य असकृत् कार्यं सृष्ट्वा सृष्ट्वा प्रतिपर्यायं कार्यस्य सृष्ट्या, कार्यस्य सृजनेन कश्चन भागः न्यूनीभवति, कारणस्य कश्चन भागः नश्यति। एवं चेत् दीर्घकालानन्तरं कारणं सर्वथा रहितमेव भवति, सर्वथा विनाश एव भवति। यदि परिणामः इत्युक्ते किञ्चित् परिवर्तते, एवम् असकृत् सृष्टिकरणेन पुनः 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 अनादि अनन्तं जगत्, अत एव जगत् सृष्टिरपि अनादि अनन्तपर्यायम् अभूत्, अनन्तपर्यायम्। अत एव केनचित् कालेन अथवा दीर्घकालेन कारणं सर्वथा विनङ्क्षति, नावशिष्यते। अत एव किन्तु परमात्मनः स्वतःसिद्धत्वं सर्वशास्त्रेषु उक्तम्। अत एव एवं परमात्मनः दीर्घकालेन नाशपक्षः न शक्यते अङ्गीकर्तुं। दीर्घकालेन नाशः कथं जायते? परिणामित्वाङ्गीकारे, कारणस्य परिणामित्वाङ्गीकारे कारणस्य नाशः निश्चितः, कारणस्य नाशः निश्चितो भवति। अत एव कारणविनाशाद् रक्षणाय, అంటే టు अवॉइड, कारणविनाशाद् रक्षणाय, कारणविनाशात् किमर्थं रक्षणीयं? कारणं न नश्यति, न शास्त्रप्रमाणेन न तर्कप्रमाणेन न अनुभवप्रमाणेन, केनचिदपि प्रमाणेन तस्य सर्वथा असत्वं न सिद्ध्यति, सर्वथा नाशः न सिद्ध्यति। अत एव परिणामः एव नाङ्गीकर्तुं शक्यते। परिणामे सति किं भवति? कारणं क्षीणं भवति, कारणं क्षीणं भवति। एवं गच्छता कालेन सर्वथा नश्यति, पूर्णतया नश्यति, विनश्यति। तस्माद् रक्षणाय परिणामः एव नाङ्गीकार्यः। अत्र परिणामपक्षः निराकृतो भवति इति आनन्दगिरिर्ब्रूते, आनन्दगिरि आचार्यः ब्रूते। परिणामपक्ष असद्वादि आदिपदेन परिणामपक्षः ग्रहीतव्यः इति। जगत्परिणामः, किन्तु जगत्परिणामः नास्ति। शास्त्रन्तु आत्मानं व्ययीकृत्य, व्ययः अपव्ययः, अपव्यय मीन्स् स्पेण्डिङ्ग् अवे, आत्मानं व्ययीकृत्य यदि कश्चन सृजति जगत्,
किं मन्यामहे तादृशं कर्तारं सृष्टिकर्तारं विवेकिनं वा अविवेकिनं वा स विवेकी वा अविवेकी वा जगत्सर्जनेन अथवा यस्य कस्यचित् कार्यस्य सृष्ट्या यदि आत्मानं क्षयीकरोति आत्मनः क्षयम् आपादयति किं स बुद्धिमान् इति वक्तुं शक्यते? आदौ आत्मस्वरूपे क्षययोग्यता अस्ति किं? क्षीणयोग्यता। निराकारस्य क्षीणयोग्यता नास्ति, साकारस्यैव भवति। साकारस्य क्षयः कथं भवति? आकारत्यागः। निराकारस्य क्षीणयोग्यता नास्ति। अत एव परमात्मा क्षीयते परिणमते इति नाङ्गीकर्तुं शक्यते। युक्तिविरुद्धः, अनुभवविरुद्धः, श्रुतिविरुद्धः कुत्रचिदपि शास्त्रेषु परमात्मनः परिणामित्वं कुत्रचिदपि नोक्तं। यत्र कुत्रचित् परिणामवत् वाक्यानि दृश्यन्ते तेषाम् अर्थः परिणामे नास्ति इति भाष्यकारैः तत्र प्रदर्शितम्। युक्तिविरुद्धः, अनुभवविरुद्धः, परमात्मा नित्यः इति वदति तदेव शास्त्रं। कूटस्थनित्यः, परमात्मा नित्यः अविकारी निर्विकारी इति वदति। नित्यनिर्विकारिणः कीदृशपरिणामः भवितुमर्हति? नित्यनिर्विकारस्य परमात्मनः स्वतःसिद्धस्य नित्यनिर्विकारस्य कीदृशपरिणामः ऊहितुं शक्यते? अत एव तत्र पारमार्थिकदृष्ट्या परिणामो नास्ति। व्यावहारिकदृष्ट्या जनाः मन्यन्ते चेत् तत् विश्वासमात्रमिति, तत् कर्मकाण्डाय उपासनाकाण्डाय उपयुज्यते। विश्वासः कर्मकाण्डार्थम् इत्युक्ते कर्माचरणाय, उपासना आचरणाय तत् उपयुज्यते इति तद् अङ्गीकुर्मः व्यावहारिकदृष्ट्या। किन्तु वस्तुतः एव आत्मनः परिणामः न शक्यते अङ्गीकर्तुम्। अङ्गीकृते किं स्यात्? किं प्रसज्यते? अङ्गीकृते सति परिणामे अङ्गीकृते किं प्रसज्यते? आत्मनः क्षयः प्रसज्यते। अत एव अत्र टिप्पणं समापयामः। असद्वाद्यादिपक्षाणां निराकरणम्। असद्वाद्यादिपक्षाः कार्यकारण उभय असद्वाद्यादिपक्षाश्च न प्रसज्यन्ते, तेषां प्रसंगो नायाति। असद्वादिपक्षः पक्षश्च प्रसंगः नायाति। आयाति चेत् सम्यक् निराकर्तुं सुनिराकृताश्च भवन्ति, सुखेनैव निराकर्तुं शक्यन्ते। सुखेनैव निराकर्तुं शक्यन्ते इत्युक्ते दोषः स्पष्टः अस्ति। दोषः स्पष्टवर्ति, यत्र दोषः स्पष्टः स्वावगम्यः, सुखेन अवगम्यः दोषः, स पक्षः सुखेन निराकर्तुं शक्यते। अत एव आदिपदमेव अनपेक्षितम् इति श्रीचरणानाम् अभिप्रायः। अस्तु, अग्रे गच्छामः। सुनिराकृताश्च भवन्ति, एतदेव खलु। एवं च सति कार्यकारणोभय असद्वाद्यादि पक्षाश्च न प्रसज्यन्ते, सुनिराकृताश्च भवन्ति। कान् लोकान् असृजता? अनन्तरं प्रश्नः। कान् लोकान् असृजता इति पृष्टे तस्य उत्तरं मन्त्रम् अम्बो मरीचिर्मरमापः इति। मूलमन्त्रं पश्य। इमान् लोकान् असृजत, स ईक्षत, ईक्षणपूर्वकं पंचभूतानि विराट हिरण्यगर्भः विराट इति आदौ सृष्टम्। अधुना जगदन्तर्गत विशेष सृष्टिः, सामान्य सृष्टिः जगन्मात्र सृष्टिः। जगन्मात्र सृष्टि इत्युक्ते पंचभूतानां सृष्टिः, पंचभूत देशकाल। तदन्तर्गत अल्पपदार्थानां सृष्टिः पंचभूत निर्मित भौतिक
भूतसृष्टिः भौतिकसृष्टिः इति। भूतसृष्टिः सामान्यसृष्टिः, भौतिकसृष्टिः भूतेभ्यः, भूतपरिणामाः भूतानां विकाराः, भूतविकाराः जलविकारा, अग्निविकारा, पृथ्वीविकारा, एवं सर्वं पंचभूतानां विकारभूताः ये तेषां सृष्टिः। या वाक्यं पठामि। एवम् इमान् लोकान् असृजत। अतएव भूतसृष्टेरनन्तरं सामान्यसृष्टेरनन्तरं भौतिकं सृजति, भौतिकपदार्थान् सृजति। केते लोकाः, लोकपालाः, लोकिनः। एतेषां त्रयाणां सृष्टिः अधुना वक्तव्या। लोकाः किमर्थं? द्विविधाः लोकाः, कर्मलोकाः, भोगलोकाः। लोकेषु कुत्रचित् कर्म कर्तुं शक्यते, अनुभवश्च भवति। मनुष्यलोकः, कर्मलोकः, अनुभवलोकश्च। किन्तु स्वर्गादिलोकाः, स्वर्गनरकादयोपि ते केवलम् अनुभवभूतलोकाः, अनुभवरूपलोकाः। तत्र नूतनकर्म कर्तुम् आचरितुं न शक्यते। पूर्वकर्मणः एव फलम् अनुभूयते, तावदेव। अत एव अत्र सृष्टेः लोकसृष्टिः, लोकपालसृष्टिः, लोकिनः के जीवाः। लोकी, लोकिनः इत्युक्ते लोकः अस्य अस्ति इति लोकी, अन्ते लोकवासिनः, लोकिनः, लौकिकाः, सामान्यजनाः सर्वेपि। एतेषां त्रयाणां सृष्टिरुच्यते अत्र। अत्र पश्यात् सामान्यसृष्टिः किमर्था? सामान्य इत्युक्ते सृष्टेः विशेषपदार्थानां सृष्टिर्नोच्यते। जगतः विशेषपदार्थानां सृष्टिर्नोच्यते सामान्यसृष्टौ। सामान्यसृष्टेः तात्पर्यं कुतः? सामान्यसृष्टौ विशेषपदार्थानां वर्णनम् अनपेक्षितं। सर्वमपि जगत् परमात्मनः सकाशात् जायते, परमात्मनि एव तिष्ठति, पुनः परमात्मन्येव विलीनाति। एवं सृष्टिस्थितिलयाः जगतः परमात्मनः सकाशात् भवन्ति। तेन कारणेन किं तात्पर्यं पर्यवस्यति? सर्वमपि जगत् ब्रह्मैव इति। ब्रह्मणा एकत्वप्रतिपादनायैव निखिलस्य जगतः ब्रह्मणा एकत्वप्रतिपादनायैव सृष्टिप्रक्रिया अनीता। एवं चेत् दोषो नास्ति। तत्र सामान्यसृष्टिः, सामान्यसृष्टिः इत्युक्ते जगति विशेषपदार्थानां चर्चा अप्रकृता। अप्रकृता मीन्स् इस् नाट् द रेलेवेंट। प्रकृता तु सर्वं जगत् सामान्यतया दृश्यते। सर्वमपि जगत् परमात्मनः सकाशात् जायते, अत एव परमात्मैव इति प्रातीतिकजगतः ब्रह्मणा एकत्वप्रतिपादनायैव सृष्टिप्रक्रिया अनीता। वेदान्ते ज्ञानकाण्डे सृष्टिप्रक्रिया, कर्मकाण्डे सृष्टिप्रक्रिया, कर्मार्थम्, उपासनाकाण्डे उपासनार्थं, तत्तद् उपासनार्थं, तत्तत् कर्मार्थं। किन्तु अत्र तु सामान्यसृष्टिरेव उच्यते। सामान्यसृष्टिरेव। अनन्तरं विशेषसृष्टिरपि। अत्र लोकाः, लोकिनः, लोकपालाः। लोकसृष्टि किमर्थः? यज्जगज्जायते तत्सर्वं ब्रह्मणः सकाशात्, आत्मनः सकाशात् जातम्। अत एव आत्मैव तिष्ठति, आत्मनं भिन्नं नास्ति इति केवलं साक्षात् वक्तुं शक्यते। एतत्तु अत्युत्तम अधिकारिणां कृते तादृश उपदेशः। किन्तु अत्युत्तम अधिकारिणः विरलाः। अत एव तेषाम् अंतःकरणशुद्ध्या अंतर्मुखत्वं सम्प्राप्य वेदान्तविचारं कुर्युः तादृशाः। अत्र लोकानां सृष्टिः, लोकपालानां सृष्टिः, लोकवासिनां सृष्टिः। एतत् सर्वं किमर्थम् इत्युक्ते एतत् व्यवहार उपयोगार्थं, कर्मकाण्ड उपासनाकाण्डस्य उपयोगाय सृष्टिरस्ति। किन्तु तत्र न तत् मुख्यतात्पर्यं।
मुख्यतात्पर्यं तस्मिन् नास्ति, विशेषपदार्थानां सृष्टौ नास्ति। सामान्यजगत् सर्वमपि परमात्मनः सकाशात् जायते, अत एव परमात्मैव, ततो नास्ति किञ्चिदपि। एतदेव तात्पर्यं मूलसृष्टेः। विशेषसृष्टेः तात्पर्यं कर्मकाण्डार्थं। किं तत् कर्मकाण्ड? अत्र उच्यते लोकाः किं कर्म आचर्य कं लोकं प्राप्नोति। कर्म आचरित्वा कं लोकं प्राप्नोति, तत्र उभयविधमप्यस्ति। कर्मकरणेन कर्मफलतया किं प्राप्नोति, फलत्वेन किं प्राप्नोति, भोगान् प्राप्नोति। लोकं सम्प्राप्य, स्वर्गादिलोकं सम्प्राप्य तत्र स्वर्गगत सुखान् अनुभवति। भोगः, तत्र भोगः जायते। तत्र स्वर्गे विद्यमानभोगः, विद्यमानसुखं पराधीनं भवति, देवतापराधीनं भवति। देवैः, तत्र शास्त्रे उच्यते देवैः सह क्रीडति इति। दक्षिणायनमार्गेण गतः, दक्षिणायनमार्गेण स्वर्गं प्राप्तः, पितृलोकं प्राप्तो वा जीवः तत्र गत्वा किम् अनुभवति इत्युक्ते सुखादिकम् अनुभवति। तत्र सुखादिकं पूर्णसुखं नास्ति, तथापि यत् सुखं लभ्यते तत् सुखं तु अपरिपूर्णम्, असम्पूर्णमेव। आदौ ईश्वराधीनं, देवताधीनमेव कर्मफलं जायते, सुखं जायते। यथा सेवकः स्वामिनं संसेव्य तत्र किमपि वित्तादिकं प्राप्नोति, सुखम् अनुभवति। एवमेव अत्र पुण्यं कृत्वा दक्षिणायनमार्गेण स्वर्गं पितृलोकं वा प्राप्य तत्र सुखम् अनुभवति। कीदृशं तत् सुखं? देवता अनुग्रहेण, इन्द्रवरुण अग्न्यादिदेवानाम् अनुग्रहेणैव प्राप्तं सुखं। तैः सह, तेषां सहैव जीवति, स्वतन्त्रतया न जीवति। स्वतन्त्रतया, तत्र स्वातन्त्र्यं नास्ति। अस्य सुखं भवति, किन्तु देवता समीपे एव तिष्ठन् देवता अनुग्रहेण फलं प्राप्नोति, सुखादिकं। किन्तु ब्रह्मलोकवासी, ब्रह्मलोकगामी तु तत्रापि सुखमस्ति, किन्तु तत्र सुखं देवता अधीनं नास्ति, आत्माधीनमस्ति। स्वयं देवतारूपो भवति, स्वयं देवतात्मा भवति। अत एव अहङ्ग्रहोपासनेन आत्मसाक्षात्कारो भवति। देवता अप्ययः, देवता तादात्म्यं प्राप्नोति। भाष्यकारः देवताप्ययः इति पुनः अप्ययशब्दं प्रयुङ्क्ते। अत एव देवतात्मानं प्राप्नोति, देवताभावं प्राप्नोति। देवताभावप्रापणे स्वर्गप्रापणे को भेदः? स्वर्गप्राप्त्या यत् सुखम् अनुभूयते तत् देवानां सहवासनिमित्तं तैः दीयते, तेषाम् अनुग्रहेणैव फलं प्राप्नोति। अत्र तु देवताभावं यदा प्राप्नोति वैकुण्ठलोके अथवा ब्रह्मलोके यदा देवताभावं प्राप्नोति तत्र अन्यदेवता अधीनः सुखानि न भवन्ति, स्वयमेव सुखानि सृष्ट्वा स्वयम् अनुभवति। अन्येभ्यः वररूपेण, आशीर्वादरूपेण अन्येभ्योऽपि ददाति, दातुं समर्थो भवति। अत एव ब्रह्मलोकवासिनः अष्टसिद्धिमन्तो भवति। अष्टसिद्धयः सन्ति तेषां सविधे। ते सङ्कल्पमात्रेण, छान्दोग्योपनिषदि यथा उक्तं, सङ्कल्पमात्रेण यद्यत् सङ्कल्पयति तत् सङ्कल्पमात्रेण पदार्थो आयाति। अहङ्ग्रहोपासकस्य एतादृशविविधसिद्धयः भवन्ति। समयोपि जातः, किन्तु द्वित्रावाक्यैः समापयामि। देवतात्मभावं यदा प्राप्नोति सः ब्रह्मलोकं गच्छति। तत्र आत्मसङ्कल्पेनैव सुखानि सम्प्राप्य अनुभवति। यद्यदिच्छति तानि लभ्यन्ते सङ्कल्पमात्रेण। अत्र तु पुण्यबलात् स्वर्गलोके दक्षिणायनमार्गेण गतः जीवः तत्र गत्वा सुखं स्वयं नानुभवति। देवैर्दत्तमेव, देवैः दत्तमेव, यावत् दत्तं तावदेव, न ततो अतिरिक्तम् अनुभवितुं न शक्यते। एवम् अस्तु। एवं भेदः। अत एव अत्र उच्यते लोकाः लोकिनः लोकपालाः।
एतेषां सृष्टिः कर्मकाण्डबोधाय। एतत् विस्तरेण अग्रे वक्ष्यामि। ओम शान्तिः शान्तिः शान्तिः। हरिः ओम श्रीगुरुभ्यो नमः। हरिः ओम तत्सत्।